अधुना वयं कालिदासस्य अभिज्ञानशाकुन्तलविषये अध्ययनं करिष्यामः। अभिज्ञानशाकुन्तले प्रथमाङ्के यदा राजा दुष्यन्तः शकुन्तलां पश्यति कण्वाश्रमे, तथा च शकुन्तला वृक्षसञ्चनं करोति, तदा वृक्षसञ्चनं कर्तुं शकुन्तलाम् अवलोक्य राजा कथयति यत् इदं किल व्याजमनोहरं वपुः तपः क्षमं साधयितुं य इच्छति ध्रुवं सनिलोत्पलपत्रधारया शमीलतां छेतुं ऋषिर्व्यवस्यति। अयं श्लोकः इदं किल अव्याजमनोहरं वपुः। अव्याजमनोहरम् इत्यस्य अभिप्रायो अस्ति निसर्गसुन्दरम्। अन्वय आधारिता संस्कृतव्याख्या इत्थं भवति यत् यः ऋषि महर्षि कण्वः अव्याजमनोहरं निसर्गसुन्दरम् इदं वपुः शकुन्तलायाः एतत् शरीरं किल खेदे किल अव्ययवस्तु खेदार्थे किल इत्यस्य व्ययस्य अत्र प्रयोगो भवति। तपःक्षमं तपोयोग्यं साधयितुं कर्तुम् इच्छति अभिलषति। स ऋषिः कण्व इत्यर्थः नीलोत्पलपत्रधारया नीलकमलदलधारया शमीलतां शमी प्रकारिकां लताम् एतत् प्रकारिकां लतां छेतुं छिद्रधातुत्वमन् प्रत्ययः कर्तितुं व्ययस्यति प्रयतति इति तथा करोति अभिज्ञानशाकुन्तले मूले। प्रस्तुत श्लोके निदर्शनालङ्कारः वर्तते। निदर्शना इत्यस्य लक्षणम् अस्ति सम्भवन् वस्तु सम्बन्धो असम्भवन् वापि कुत्रचित् यत्र बिम्बानुबिम्बत्वं बोधयेत् सा निदर्शना। ध्रुवम् इत्यस्य प्रयोगत्वात् अत्र उत्प्रेक्षालङ्कारोऽपि वर्तते। ध्रुवं कुत्र प्रयोगो भवति ध्रुवस्य पश्यतु तावत् श्लोके ध्रुवं स नीलोत्पलपत्रधारया इत्यत्र ध्रुवम् अतएव ध्रुव इति प्रयोगतत्वात् अत्र उत्प्रेक्षालङ्कारः मन्ये शङ्के ध्रुवं प्रायो नूनमित्येव माद्भिः उत्प्रेक्षा व्यज्यते शब्दैरिव शब्दोऽपि तादृशः एतन्नियमः तत्र उत्प्रेक्षा अलङ्कारः। वर्णावृत्तित्वादत्र श्रुत्यनुप्रासः अनुप्रासः शब्दसाम्यं वैषम्येऽपि स्वरस्य यत् इति साहित्यदर्पणे। अत्र श्लोके अस्मिन् वंशस्तवृतं वर्तते। अस्य लक्षणं जतौ तु वंशस्तमुदीरितञ्जरौ अर्थात् क्रमशः जगण तगण जगण रगण अनेन प्रकारेण 12 वर्णाः भवन्ति। नाट्यालङ्कारदृष्ट्या अत्र अभिप्राय इति नाट्यालङ्कारस्य निर्देशोऽपि भवति। अभिप्रायस्तु सादृश्यात् अभूतार्थप्रकल्पना इति नाट्यशास्त्रे उक्तम्। व्ययस्यति इत्यस्य शब्दस्य अपि प्रयोगो अत्र विहितः। व्ययस्यति इत्यस्य वि उपसर्गत्वात् अवधातोः अवरक्षणे धातोः सो लट् लकारः। अधुना शकुन्तला कथयति सखी अनुसूये अरे सखी अनुसूये अतिपिनद्धेन वल्कलेन प्रियं वदया नियन्त्रितास्मि शिथिलय तावत् एतत्। प्रियं वदा इति शिथिलयति रङ्गमञ्चे प्रियं वदा सहासम् अत्र पयोधर विस्तारयित्री आत्मनो यौवनम् उपालभस्व। तत्र हासनमपि वर्तते नाटके क्वचित्। हास्याभावात् नाटको न भवति, नाटकं नाटको न भवति। अतएव हास्यस्यापि आवश्यकरूपेण नाटके अभिनयो भवति। मां किम् उपालभसि। प्राकृतभाषायां तु एत्यपयो अर वित्थार
इत्ताम अत्तणो यौवनम उवालय किम उवालहसि। मूलरूपे तु स्त्रियः नाटके प्राकृत प्राकृतभाषायामेव कथयन्ति वदन्ति वा, किन्तु सौकर्यत्वात् संस्कृतस्यापि प्रयोगो भवति अधुना लेखने। अग्रे च राजा कामम् अनुरूपम् अस्या वपुषो वल्कलं न पुनर् अलङ्कार स्त्रियं न पुष्यति कुतः। अधुना श्लोको अति महत्वपूर्ण श्लोको अयं। परीक्षायां वारं वारं पृच्छति परीक्षकेन, तत्तावत् श्रूयताम्। सरसिजमनुविद्धं शैवलेनापि रम्यं मलिनमपि हिमांशोर्लक्ष्मीं तनोति इयमधिकमनोज्ञा वल्कलेनापि तन्वी किमिव हि मधुराणां मंडनं नाकृतीनाम्। अर्थात शैवलेन जलनील्या, जले नीली नामक पादपोऽपि भवति। शैवलेन जलनील्या अनुविद्धमपि संसक्तमपि सरसिजं कमलं रम्यं मनोहरं भवति जायते। मलिनमपि कृष्णवर्णयुक्तमपि लक्ष्मकलङ्कः हिमांशोः चन्द्रस्य लक्ष्मीं शोभां तनोति विस्तारयति। वल्कलेनापि साधारणवृक्षत्वचापि इयम् एषा तन्वी कृशाङ्गी शकुन्तला अधिकमनोज्ञा अतिमनोहरा अस्ति। हि यतः मधुराणां स्वभावतः सुन्दराणाम् आकृतीनाम् अवयवानां किमिव वस्तु मण्डनं भूषणं न भवति, अपि तु रम्याणां सर्वमेव मण्डनं भवति। रम्याणां पुरुषाणां स्त्रीणां वा कृते सर्वमेव रम्यं भवति। सर्वमेव आभूषणं वस्त्रं वा वस्त्राणि वा रम्याणि वा भवन्ति। अत्र प्रतिवस्तुपमा अलङ्कारः। प्रतिवस्तुपमायाः लक्षणं प्रतिवस्तुपमा साक्षात् वाक्योर्गम्य साम्योः एकोऽपि शब्दः सामान्यो यत्र निर्दिश्यते पृथक्। चतुर्थचरणे सामान्य कथनेन विशेषकथनस्य समर्थनत्वात् अत्र अर्थान्तरन्यास अलङ्कारः। वृत्त्यनुप्रास छेकानुप्रासोऽपि अत्र वर्तते। अत्र खलु मालिनी छन्दः। मालिनी इत्यस्य लक्षणं ननमययुतेयं मालिनी भोगिलोकैः। 15 वर्णानां छन्दो वर्तते मालिनी। अत्र नाट्यशास्त्रदृष्ट्या माधुर्य नामक स्वाभाविक अलङ्कारोऽपि वर्तते। सर्वावस्थासु विशेषेषु माधुर्यं रमणीयता इति नाट्यशास्त्रे। वल्कलेनापि तन्वी अधिकमनोज्ञा इति कथनात् प्रसिद्धि नामक नाट्यविभूषणोऽपि प्राप्यते। अत्र प्रसिद्धिः लोकविख्यातिर्वाक्येरर्थप्रसादनम् इति नाट्यविभूषणस्य लक्षणम्। अतिपिनद्धेन अधुना सरसिजातं सरस धनजन दण्ड प्रत्यय सप्तम्यां जनिर्ड इति सूत्रेण अनुविद्धम् इत्यस्य व्युत्पत्तिर्भवति। अनुविधक्ता प्रत्ययः रम्यं रमयत् प्रत्ययः तनोति विस्तारयति तनुलट् प्रत्ययः मनोज्ञा मनोजानाति इति मनोज्ञः मनज्ञा का टाप प्रत्ययः अजाद्यतश्टाप अजादिनामकारान्तस्य च वाच्यम् इति यत् स्त्रीत्वं तत्र धोत्ये टाप स्यात् यदि अजाद्यतश्टाप इत्यस्य वृत्तिः। विस्तारयति तनोति तनु धातुः लट् लकारः। किमिव हि मधुराणां मण्डनं नाकृतीनाम् इयं खलु कालिदासस्य अतिप्रसिद्धा सूक्तिर्वर्तते। सूक्तिकथनात् शकुन्तलायाः अनुपम सौन्दर्यस्यापि व्यञ्जना भवति। तथा च अत्र उपमा इत्यस्यपि उत्कृष्टम् उदाहरणं वर्तते। वस्तुतस्तु अत्र प्रतिवस्तुपमा
तथापि अभिज्ञानशाकुन्तले सर्वप्रसिद्धेषु श्लोकेषु सर्वप्रसिद्धेषु श्लोकानां वा अस्य श्लोकस्य गणना भवति। धन्यवादः।